श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ प्रथमोऽध्यायः। जन्माद्यस्य तन्मयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत् सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोजितकैतवोऽत्र परमो निर्मतसराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरुर्गलितं फलं शुकमुखाद्रमितद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। नैमिषे निमिषक्षेत्रे ऋषय शौनकादयः शत्रं स्वर्गाय लोकाय सहस्रशममाशत। तैकदा तु मुनयः प्रातर्हुतहुताग्नय शतकृतं श्रुतमासीनं पप्रक्षुरिदमादरात्। ऋषय ऊचु त्वया खलु पुराणानि शेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यन्युत। यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनय सूत परावरविदो विदु। वेत्त्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहाद् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युतं। तत्र तत्रञ्जसायुष्मन् भवता यद् विनिश्चितं पुंसामेकान्ततः श्रेयस्तन्न संशयितुमर्हसि। प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जना मन्दा सुमन्दमतयो मन्दभाग्या ह्युपद्रुतान्। भूरिणि भूरि कर्माणि श्रोतव्यानि विभागश अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया। ब्रूहि नः श्रद्धानानां येनात्मा सम्प्रसीदति सूत जानासि भद्रं ते भगवान् सात्वतं पति। देवक्यं वसुदेवस्य जातो यस्य चिकीर्षया तन्न शुश्रूषमाणाना मर्हस्यज्ञानुवर्णितुं। यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्न संसृतिं घोरां यन्नाम विवशो गृह्णन्। ततः सद्यो विमोच्येत यद्विवेति स्वयं भयं यत्पाद संश्रया सूत मुनय प्रशमायनः। सद्य पुनन्त्युपस्पृष्टा स्वरधुन्यापोनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेऽन्यकर्मणः। शुद्धिकामो न शृणुयां द्यशकलिमलापहं तस्य कर्माण्युदाराणि परिगीतानि शूरिभिः। ब्रूहि नः श्रद्धानानां लीलया ददतः कला अथ ख्याहि हरेर्धीमन् नवतारकथा शुभा। लीला विदधत स्वैरमीश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे। यशृण्वातं रसज्ञानं स्वादु स्वादु पदे पदे कृतवान् किल बिर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गुणकपटमानुषः। कलिमागतमाज्ञाया क्षेत्रेऽस्मिन् वैष्णवे वयम्
आसीना दीर्घसत्रेण कथायां सक्षणा हरे त्वं न सन्दर्शितो धात्रा दुस्तरं निस्थितिर्शतां कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मणे धर्मवर्मणि स्वं काष्ठा मधुनोपेते धर्मः कं शरणं गतः। जय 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 श्रीमद्भागवते महापुराणे पारमहंस्यं संहितायां प्रथमस्कन्धे नमिषोपाख्यायने प्रथमोत्सवः हरे नमः।